इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। केन्द्रीय प्रशासनेन अल्पमूल्यात्मकानां यूपीआई इति माध्यमेन दीयमानानां धनदानादानानां प्रोत्साहनाय 1500 कोटिरूप्यकाणां प्रोत्साहन योजना स्वीकृता। असम प्रदेशस्य नामरूप इत्यत्र उर्वरक संयन्त्रस्य स्थापनाय स्वीकृतिः च प्रदत्ता। भारतदेशः 35-द्विसहस्रतम वर्षं यावत् अंतरिक्ष स्टेशन इति नाम्ना स्वकीयम् अंतरिक्ष स्थानकं भवेत् इति धिया योजनां निर्मापयन्नस्ति। 40-द्विसहस्र वर्षं यावत् भारतीय अंतरिक्ष यात्री चन्द्रमसि भविष्यति च। नासा इत्यस्य अंतरिक्ष यात्रिणौ सुनीता विलियम्स बुच बिल्मोर इत्येतौ नवमासं यावत् अंतरिक्ष क्षेत्रे यात्रां समाप्य अद्य प्रातः स्पेस एक्स क्रू ड्रैगन इत्यस्मिन् अंतरिक्षयाने समारुह्य धरायां प्रत्यावर्तितौ। राष्ट्रपति द्रौपदी मुर्मू प्रधानमन्त्री नरेन्द्र मोदी च सुनीतायाः प्रत्यावर्तनाय नासा इत्यस्मै वर्धापनानि अयक्षताम्। अपि च अद्य भारत मालदीव देशयोः पादकन्दुकदले भारतस्य शिलॉग इति क्षेत्रे अन्ताराष्ट्रिय द्वन्द्वं क्रीडतः। अथ वार्ताः विस्तरेण। केन्द्रीय प्रशासनेन अल्पमूल्यात्मकानां यूपीआई इति माध्यमेन दीयमानानां धनदानादानानां प्रोत्साहनाय 1500 कोटिरूप्यकाणां प्रोत्साहन योजना स्वीकृता। असम प्रदेशस्य नामरूप इत्यत्र उर्वरक संयन्त्रस्य स्थापनाय स्वीकृतिः च प्रदत्ता इति राज्यसभायां स्वास्थ्यमन्त्रिणा जगत्प्रकाश नड्डा इत्यनेन प्रोक्तम्। भारतदेशः 35-द्विसहस्रतम वर्षं यावत् अंतरिक्ष स्टेशन इति नाम्ना स्वकीयम् अंतरिक्ष स्थानकं भवेदिति धिया योजनां निर्मापयन्नस्ति। सर्वाः अपि योजनाः यदि सुचारुतया ससमयं सम्पन्नाः भविष्यन्ति तर्हि 40-द्विसहस्र वर्षं यावत् भारतीय अंतरिक्ष यात्री चन्द्रमसि भविष्यति इति अद्य प्रधानमन्त्री कार्यालय राज्यमन्त्री डॉ जितेन्द्र सिंह लोकसभायाम् एकस्य पूरक प्रश्नस्योत्तरे अवदत्। भारत की योजना है कि हमारा एक अपना अंतरिक्ष स्टेशन हो जिसका हम नाम भारत अंतरिक्ष स्टेशन रखें, और यदि सब कुछ योजना अनुसार चलता रहा तो सन 2040 को एक भारतीय मूल का व्यक्ति चांद पर उतारने की भी योजना है। श्री सिंहेन प्रोक्तं यत् चन्द्रयान 4 इत्येतत् द्वाभ्यां प्रक्षेपणयानाभ्यां प्रक्षेपयिष्यते। अपि च चास्मिन् घटकपञ्चकं भविष्यति। गगनयानाय चिताः 4 यात्रिणः जनसम्पर्कात् दूरं किमर्थं स्थापिताः सन्तीति प्रश्नस्योत्तरे श्री जितेन्द्र सिंह उक्तवान् यत् ते एतदर्थं जनसम्पर्कात् वारिताः सन्ति यतोहि तेषां चित्तवृत्तयः नियन्त्रिताः स्युः, येन तेषां सम्पर्कः तादृशेभ्यः वस्तुभ्यः गतिविधिभ्यः वा न भवेत् येन तेषां चित्तवृत्तयः विचलिताः भवितुं शक्नुवन्ति इति। तेनोक्तं यत् वर्षान्तं यावत् एकया महिला रोबोट इत्यनया साकं गगनयानस्य परीक्षणोद्गमनं समारप्स्यते। नासा इत्यस्य अंतरिक्ष यात्रिणौ सुनीता विलियम्स बुच बिल्मोर इत्येतौ 86-200 दिनानि यावत् अंतरिक्ष क्षेत्रे यात्रां समाप्य अद्य प्रातः स्पेस एक्स क्रू ड्रैगन इत्यस्मिन् अंतरिक्षयाने समारुह्य धरायां प्रत्यावर्तितौ। तयोः यानम् अन्यैः सहयात्रिभिः समम् अमेरिकायाः खात्यां पैराशूट इत्येतेषां सहयोगेन अवतरितम्। अनेनैव सह अंतरिक्षयात्रिभिः सह नासायाः निकगेह रूस देशस्य अलेक्जेंडर गोर्वुनोव इत्येताभ्याम् अपि स्वकीया यात्रा समापिता। एतेषां समेषां धारायाम् अपि जीवनं सुकरं सामान्यं च भवेदिति मत्वा 45 दिवसात्मकः पुनर्वास कार्यक्रमः समारब्धोऽस्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना ते सर्वेऽपि अंतरिक्षयात्रिणः वर्धापिताः प्रशंसिताश्च। सहैव हि तेन तेषामपि प्रशंसा कृता येषां सत्प्रयासैः अंतरिक्षयात्रिणां सुरक्षिततया धराधाम्नि प्रत्यावर्तनं सुकरं जातम्। सामाजिक प्रसार तन्त्रजाले प्रसारिते सन्देशे प्रधानमन्त्रिणा उक्तं यत् सुनीता विलियम्स इत्यनया सह क्रू 9 इत्यस्य अंतरिक्षयात्रिभिः पुनरेकवारं सिद्धिं कृतं यत् दृढतयाः वास्तविकं तात्पर्यं किं भवतीति। अनन्त अज्ञात शून्यस्य सम्मुखे तेषां दृढसंकल्पः सर्वदैव लक्षशः जनान् सम्प्रेरयिष्यति। सुनीता विलियम्स इत्यस्याः भावनाः प्रयासाञ्च समुद्घाटयन्
श्री मोदी उक्तवान् यत् तया स्वकीये सम्पूर्णे जीवने वृत्तौ च एतत् उदाहरणत्वेन प्रस्तुतं यत् कथं तस्याः भावनाः सन्ति, कथञ्च सत्प्रयासैः सा संवलितास्तीति। राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया क्रू 9 इत्यभियानस्य धरायां कुशलतया प्रत्यावर्तनाय नासा इत्यस्य सर्वम् अपि दलं वर्धापनानि सन्ति। सामाजिक संचार तन्त्रजाले प्रसारिते एकस्मिन् सन्देशे राष्ट्रपतिना प्रोक्तं यत् भारतस्य पुत्र्या सुनीता विलियम्स इत्यनया तस्याः सहयात्रिभिश्च स्वस्य दृढतायाः समर्पणश्च कथमपि पराजयं न स्वीकरिष्यामीति भावनयाः च परिचयो दत्तः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां 25,अधिक-2000तमवर्षस्य रायसीना संवादे राष्ट्रिय सुरक्षायाः चिन्तेति विषयम् अधिकृत्य सम्बोधितवान्। वैश्विक आर्थिक रणनीतिषु परिवर्तनं प्रकाशयन् सः अवदत् यत् साम्प्रतिकं विश्वं राष्ट्रिय सुरक्षायां ध्यानं दत्त्वा वाणिज्यिक निर्णयान् स्वीकरोतीति युद्धि इति पूर्वं नाभवत्। डॉक्टर जयशंकरः आरेखितवान् यत् इदानीं देशाः केवलं व्यय प्रभावशीलतायाः अपेक्षया सुरक्षित विश्वासनीय सहभागितायां प्राथमिकतायाः ध्यानं कुर्वन्ति। भारतस्य वाणिज्यिक विमर्शस्य चर्चां कुर्वन् सः अवदत् यत् भारतदेशः अधुना यूरोपीय संघस्य यूके अमेरिका देशैः सह 3 बृहत् व्यापार संवादेषु संलग्नः अस्तीति। सूचना प्रसारण मंत्री अश्विनी वैष्णवः उक्तवान् यत् आभासीय माध्यमैः सम्पद्यमानानां द्यूतक्रियाकलापानां निवारणे महत्वपूर्णः परिष्कारः अभवत्। गतवर्षे 97,000 यावत् द्यूत अन्तर्जालानि प्रतिबन्धितानि आसन्। अद्य लोकसभायां पूरक प्रश्नानाम् उत्तरं ददन् श्री वैष्णवः अवदत् यत् केन्द्रं राज्यं च एतादृशानां क्रियाकलापानां निवारणाय मिलित्वा कार्यं कर्तव्यं भवति। तथा च आन्तर्जालिकापराध सम्बद्धाः सर्वे विभागाः समन्वयेन कार्यं कुर्वन्ति। एजेंसीज है, चाहे वो केंद्र सरकार की हो, चाहे राज्य सरकारों के प्रयास हो, चाहे इंटरनेशनल बॉडीज के प्रयास हो, इन सब का कोऑर्डिनेशन होने से एक सिग्निफिकेंट इंप्रूवमेंट भी आया है। और मैं बताना चाहूंगा कि जहां 2022 में मात्र 24 के आसपास बेटिंग और गैम्बलिंग की वेबसाइट्स को बैन किया गया था, 22 में मात्र 14 के आसपास जहां हो पाई थी, वहां 2024 में आते आते 1097 बेटिंग और गैम्बलिंग की साइट्स है, उसको ब्लॉक किया गया है। श्री वैष्णवः अवदत् आन्तर्जालीय नकारात्मक प्रभावानां विषये समाजे जागरूकता आगच्छति इति। आतंकवादं विरुध्य शून्य सहिष्णुतायाः नीतिः सर्वकारेण स्वीकृता अस्ति, येन देशे आतंकवाद घटनासु महती न्यूनता सञ्जाता अस्ति। अद्य राज्यसभायाम् उत्तरं ददन् गृहराज्यमन्त्री नित्यानन्द रायः उक्तवान् यत् केन्द्र सर्वकारः देशात् आतंकवादस्य उन्मूलनार्थं कठोराचरणं कुर्वन् अस्ति। मोदी सरकार की नीति आतंकवाद खिलाफ जीरो टॉलरेंस की नीति है और उस पर तत्परता से काम हो रहा है। आतंकवाद का समूल नाश हो, सरकार इसके लिए कठोर से कठोर कार्रवाई कर रही है और आतंकवादी गतिविधियों में काफी कमी देखी गई है। इसके लिए यानी आतंकवाद से लड़ने के लिए जो कदम उठाए गए हैं, कानूनी ढांचों को मजबूत किया गया है। श्रीरायः अवदत् यत् देशात् बहिः अपि आतंकवाद सम्बद्धानां घटनानां क्रियाकलापानां च अन्वेषणार्थम् अधिक शक्तियुतं राष्ट्रिय निरीक्षाभिकरणं सर्वकारेण सुदृढं कृतमिति। सः अवदत् यत् NIA इत्यभिकरणं लंदन नगरस्थे भारतीय उच्चायोगेन सैन्य फ्रांसिस्को इत्यत्र भारतस्य महावाणिज्य दूतावासे च जाताक्रमणयोः सम्बन्धित घटनानाम् अन्वेषणं कुर्वदस्ति। पंजाब प्रान्तस्य कृषकाणां उपवेशनं सम्पन्नम्। उपवेशनमिदं चण्डीगढ़ इति केन्द्रशासित प्रदेशे केन्द्र राज्य सर्वकारयोः प्रतिनिधीनां मध्ये होरात्रयात्मकम् आसीत्। अद्य भारत मालदीव देशयोः पादकन्दुक दले भारतस्य शिलॉग इति क्षेत्रे अन्ताराष्ट्रिय द्वन्द्वं क्रीडतः इति वार्ताः।